शंखी चक्री चनंदकी श्रीमान नारायणो विष्णुर्वासुदेवो विरक्षतु वनमाली गति शंखी शंखी चक्री चनंदकी श्रीमान नारायणो विष्णुर्वासुदेवो विरक्षतु वासुदेवो विरक्षतोन्नमयिति प्रतिमानाम्यः पेण्डुकुलगोत्रे प्रवीणावधेयस्य वैसलगोत्रे प्रशान्तनावधेयस्य भारद्वाजगोत्रे विदुश्रीनाम्यः भारद्वाजगोत्रे सत्यवर्धनावधेयस्य भारद्वाजगोत्रे योगानन्दनावधेयस्य भार्गवसगोत्रेन्द्रजानाम्यः श्रीवत्सगोत्रे वेङ्कटरमणावधेयस्य शुभगोत्रे हेमलतानाम्यः शुभगोत्रे मल्लेशमानावधेयस्य पालमल्लगोत्रे नवीनकुमारनामधेयस्य पडगसगोत्रे सहस्रश्रीनाम्यः भारद्वाजगोत्रे श्रीशानाम्यः मदनगोत्रे भुवन्नामधेयस्य विष्णुगोत्रे भावनानाम्यः विष्णुगोत्रे पूजितानाम्यः सर्वेषां मूलानक्षत्रजातानां सर्वशुभफल अवाप्त्यर्थं श्रीविष्णुसहस्रनाम पारायणं च करिष्यामः।